येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मनुत्यजम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रपरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवती शुद्धगणाविवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। अस्तु, इदानीं प्रगृह्यसंज्ञाम् अधिकृत्य इदं प्रकरणं प्रचलितं वर्तते, यत्र ईदूदे द्विवचनं प्रगृह्यम् इत्यारभ्य अधसोमात् शे इति एतत् सूत्रत्रयम् अस्माभिः दृष्टं पूर्वम्। इदानीम् अन्यत्र प्रकरणे उक्तस्य निपातस्य अस्मिन् प्रकरणे प्रगृह्यसंज्ञां शास्ति सूत्रकारः। निपातसंज्ञाप्रकरणं तावत् प्रथमाध्यायस्य चतुर्थे पादे एकसंज्ञाधिकारे विहितं वर्तते। सा संज्ञा कुत्र विहिता इति चेत् एकसंज्ञाधिकारे विहिता वर्तते। प्राग्रीश्वरान् निपाताः इति तत्र सूत्रं वर्तते। अधिरीश्वरे इति सूत्रात् प्राक् यानि सूत्राणि उक्तानि तत्र प्रादीनां निपातसंज्ञा भवति इति तत्प्रकरणस्य अर्थः। तत्र उक्तस्य निपातस्य अस्मिन् प्रकरणे प्रगृह्यसंज्ञा विधीयते। पश्यामः। निपात एकाजनाङ् इति इदं सूत्रं वर्तते। निपातः एकाच् अनाङ् इति त्रिपदात्मकम् इदं सूत्रं भवति। निपातः एकाच् अनाङ्, निपात एकाच् अनाङ् इति सूत्रम्। तत्र निपातसंज्ञा एकसंज्ञाधिकारे तत्र चतुर्थे पादे प्रथमाध्यायस्य चतुर्थे पादे विहिता वर्तते। तेषां निपातानां संज्ञान्तरविधानम् अत्र शास्ति। किमर्थं तत्रैव नोक्तम् इति चेत् तत्र एकसंज्ञाधिकारे तस्य विहितत्वात्, निपातानां तत्र एकसंज्ञाधिकारे विहितत्वात् तत्र अथवा निपातसंज्ञा तिष्ठति अथवा प्रगृह्यसंज्ञा तिष्ठति। निपातसंज्ञा प्रगृह्यसंज्ञा च इति एतदुभयं तत्र स्थातुमशक्यम् इति कृत्वा एकस्य उभयसंज्ञाकरणम् अशक्यम् इति कृत्वा सूत्रकारः किं चिन्तयति, अत्र निपातानां संज्ञां शास्मे अत्र शास्महे इति कृत्वा तत्र शास्मः इति कृत्वा तत्र किं करोति सूत्रकारः, निपातसंज्ञां शास्ति। अत्र एकसंज्ञाधिकारे विहितस्य निपातस्य तस्मिन्नेव प्रकरणे संज्ञान्तरयोग असम्भवात् अत्र संज्ञाविधानम्। एकाजिति कर्मधारयः उत बहुव्रीहिः इति प्रश्नः आयाति। निपात एकाच् अनाङ् इति पदत्रयं दृष्टमत्र। निपातः इति एकं पदं, तत्र तु संज्ञा। एकाजिति पदम् अत्र शङ्कां जनयति। कासौ शङ्का इति चेत् तत्र एकाच् इति शब्दस्य इति शब्दे कः समासः इति, किं कर्मधारयः समासः क्रियते वा अथवा बहुव्रीहि समासः क्रियते वा इति। को वात्र विशेषः, यदि एकाच् इति पदस्य कर्मधारये वा बहुव्रीहौ वा कः व्यत्यासो भवति इति चेत् कर्मधारयस्तावत् एकश्चासौ अच्च इति यः एव एकाज्रूपः भवति, एक एव भवेत् स च अज्रूपश्च भवेत् इति अर्थः भवति कर्मधारयस्य। बहुव्रीहौ सति एकः अच यस्मिन् अथवा एकः अच यस्य इत्यर्थे तावत् बहुव्रीहिसमासः भवति। अनयोर्मध्ये कः भेदः भवति इति चेत् तत्र अ इति निपातः वर्तते, प्र इति च निपातो वर्तते। प्रशब्दस्यापि निपातसंज्ञा अस्ति, अ इति शब्दस्यापि निपातसंज्ञा अस्ति। तत्र बहुव्रीहौ समासे सति प्र इत्यस्यापि प्रगृह्यसंज्ञा प्राप्नोति।
कर्मधारये सति अ इत्यस्यैव प्रगृह्यसंज्ञा भवति। कुतः इति चेत् अ इति अत्र एकाज्रूपः निपातः। प्र इत्यत्र एकः अच् अवयवकः निपातः। प्र इति समुदायस्य पकाररेफ अकाराणां समुदितस्य तावत् तत्र प्रगृह्यसंज्ञा निपातसंज्ञा विहिता। इदानीं समुदाये अकारः विद्यते, अकारः अस्य अस्ति अथवा एकः अच् अस्य इति कृत्वा एकाच् प्र। एकश्चासौ अच्च इति अ इति प्रादिः। अकारोपि निपातसंज्ञकः सः एकाज्रूपः वर्तते। प्र इत्यपि निपातसंज्ञकः अयम् एकाज् इति व्यपदेशं वहति। कथं? बहुव्रीहिसमासे एकः अच यस्य इति कृत्वा। तथा सति प्र इत्यस्यापि प्रगृह्यसंज्ञा भवति, तेन बहुत्र दोषो भवति। तर्हि कथमत्र व्यवस्था इति चेत् व्यवह्रिपणोः समर्थयोः इत्यादि निर्देशात्। व्यवह्रिपणोः समर्थयोः वि अव इति उपसर्गद्वयं तत्र निर्दिष्टं वर्तते। तत्र निपातो एतो वि च अवश्च इति। वि अव इति अनयोः उपसर्गयोर्मध्ये यदि एकाच् समासः, एकाच् इत्यत्र बहुव्रीहिसमासः अङ्गीक्रियते तर्हि एकाच् इति शब्देन वि इत्यस्य प्रगृह्यसंज्ञा स्यात्। तथा सति अवशब्दे परे अत्र यणादेशः नैव सिद्ध्यति। वि अवह्रिपणोः इति पृथगैव निर्देशः स्यात्। परन्तु सूत्रकारः कथं रचयति सूत्रम् इति चेत् व्यवह्रिपणोः समर्थयोः इति तत्र सन्धिकार्यं कृत्वा निर्दिशति सूत्रम्। अतः तत्र ज्ञायते अत्र बहुव्रीहिसमासः नैव अङ्गीकृतः, अत्र तु तावत् कर्मधारयसमासः स्वीकृतः इति। अवगतं वा? हरि ओम। व्यवहृपणयोः समर्थयोः ये समझ में नहीं आया थोड़ा। हाँ, व्यवहृपणोः समर्थयोः इति एकं सूत्रं वर्तते। एतदेकं सूत्रं व्यवहृपणोः समर्थयोः दिवस्तदर्थस्य विभाषोपसर्गे इति कृत्वा तत्र सूत्रं वर्तते। तत्र द्वितीये अध्याये तृतीये पादे इदं सूत्रमेकं वर्तते। तत्र वि इति एकं पदम्, अव इति एकं पदं, तत्र उपसर्गो वर्तते। वि अव हृ पण। वि उपसृष्टस्य अव उपसृष्टस्य अथवा व्यव इति उपसृष्टयोः हृधातोः पणधातोश्च व्यवहरति इत्यस्मिन् अर्थे व्यवहृपणोः समर्थयोः इति सूत्रे तत्र तृतीया विभक्तिर्वा चतुर्थी विभक्तिर्वा काचित् विधीयते, तत्र अथवा षष्ठी विभक्तिः विधीयते मन्ये। तत्र व्यवहृपणोः समर्थयोः इत्यस्मिन् सूत्रे वि प्लस अव व्यव इति निर्देशः कृतः। यदि निपात एकाजनाङ् इत्यस्मिन् सूत्रे एकाच् इति पदेन बहुव्रीहिः स्वीक्रियते चेत्, बहुव्रीहिसमासः एकाच्, एकः अच यस्य इति एकाच् इति उच्यते चेत् तर्हि वि इति शब्दोपि एकाच् एव खलु। वि शब्दः एकाच् अस्ति, तर्हि निपात एकाच् अनाङ्, अयम् आङ् रूपो वर्तते वा वि? आङ् वर्जितः यः निपातः एकाच् रूपः। एकाच् इत्युक्ते एकः अच यस्य इति बहुव्रीहिसमासः। तर्हि वि शब्दस्यापि अनेन सूत्रेण निपात प्रगृह्यसंज्ञा प्राप्नोति स्म। यदि अनेन सूत्रेण प्रगृह्यसंज्ञा अस्ति चेत् तर्हि वि प्लस अव व्यव इति कथं भवति सिद्धि? सन्धिकार्यं न भवति खलु तत्र। सन्धिकार्यं निर्दिशति, सन्धिकार्यं कृत्वा सूत्रं निर्दिशति। तत्र व्यवहृपणोः इति करोति। व्यवहृपणोः इत्यत्र सन्धिकार्यं कृत्वा प्रकृतिभावम् अकृत्वा निर्दिशति सूत्रकारः। तेन कथं किं ज्ञायते इति चेत् सूत्रकारस्य अयं व्यवहारः व्यवहृपणोः समर्थयोः इत्यत्र वि शब्दस्य अवशब्दस्य मध्ये सन्धिकार्यं कृत्वा प्रकृतिभावम् अकृत्वा निर्देशः किं ज्ञापयति इति चेत् अत्र एकाच् इति पदे बहुव्रीहिसमासः नाश्रितः इति। अत्र कर्मधारयसमासः एव आश्रितः इति।
आङ् इत्यस्य कः भेदः? आङ् इत्यपि वि इत्यस्य समानमेव खलु? आङ् न न इत्यस्य न आङ् नकारः इति संज्ञा नकारः ङित्संज्ञया गच्छति, ङित्संज्ञाद्वारा गच्छति, आकारः एव तिष्ठति। प्रयोगे अयम् आकारः वर्तते, सर्वत्र आकार एव श्रूयते प्रयोगे। तत्र अर्थभेदार्थम् अथवा अर्थभेदः वर्तते आकारस्य इति निदर्शनार्थम् अयं ङकारः उपायरूपेण तत्र निर्दिश्यते। तदा कर्मधारय समासे अपि प्र इत्यस्य विशेषणं विशेषेण बहुलम् इति कर्मधारये कृते अपि कः भेदः भवति? प्र इत्यस्य एकः अच् भवति किल? एक एव अच् इति, एक एव अच् इति स्यात् तत्र। एकश्चासौ तदेव अच् इति, एक एव स्यात्, सः अच् एव स्यात्। तथा अस्ति वा अत्र? नास्ति नास्ति, प्र इत्यत्र नास्ति, एकः अस्ति, तथा नास्ति तत्र। तादृशः ये निपाताः भवन्ति, तादृशाः ये निपाताः यः एक अज्रूपः, एकः एव स्यात्, सः अजेव स्यात् इत्येवं रूपः यदि निपातः भवति तर्हि तस्य अनेन सूत्रेण प्रगृह्यसंज्ञा विधीयते। अवगतं वा? नीलोत्पलं तथा। हा सत्यं सत्यं, कर्मधारय समासः तथैव तथैव। अस्तु, इदानीं वृत्तिं पश्यामः। तदेव बहुव्रीहिसमासस्य या शङ्का उत्थिता मनसि तं वारयन् वृत्तिकारः वदति, तां शङ्कां वारयन् वदति। एकश्चासौ अच्च एकाच् इति वदति। समासस्य विग्रहवाक्यं निर्दिश्य सूत्रार्थं वर्णयति। एकश्चासौ अच्च इति एकाच् निपातः य एकाज् आङ् वर्जितः सः प्रगृह्यसंज्ञो भवति। निपातो य एकाच् आङ् वर्जितः सः प्रगृह्यसंज्ञो भवति इति वृत्तिः। निपातः स्यात् स च एकाच् स्यात्, परन्तु तत्र आङ् वर्जितः स्यात्। आ इति एकः निपातो वर्तते, तं वर्जयित्वा तत्र ये एकाज्रूपाः निपाताः सन्ति तेषाम् अनेन सूत्रेण प्रगृह्यसंज्ञा भवति। उदाहरणं प्रदर्श्यते। अ अपेहि, इ इन्द्रं पश्य, उ उत्तिष्ठ इति। आ एवं नु मन्यते मन्यसे, आ एवं किल तत् इत्यपि उदाहरणद्वयम्। अवगतं वा? इदानीम् उदाहरणम् एकैकशः पश्यामः। उदाहरणानि यानि प्रदर्शितानि तत्र एकैकषु विवरणं प्रथमम् उदाहरणं किम् अस्ति? अ अपेहि इति। अत्र अकारस्य कः अर्थः इति पश्यामः। तत्र वर्धमानः इति एकः विद्वान् वर्तते। सः किं वदति स्म? स्वरादिः निपातः यदि स्वरादिर्भवति तर्हि संबोधन भर्त्सन अनुकंपा पूरणेषु यथासंभवं भवति इति वर्धमानः। तत्र संबोधने अर्थे भर्त्सने च अर्थे अनुकंपायां पूरणेषु भवति, यथासंभवम् उदाहरणानि प्रदर्शनीयानि इति। तस्य अयम् अभिप्रायः। अ इति निपातः यः वर्तते सः संबोधने प्रयुज्यते। अ आगच्छ इति वदामः। अ आगच्छ इत्युक्ते अरे आगच्छ इत्यर्थः। अभावे तस्य उदाहरणं पश्यामः। तत्र संबोधने अ आगच्छ, अभावे कथं भवति? अकारस्य प्रयोगः भवति। उदाहरणार्थम् अऋणी, अयं पुरुषस्तु अऋणी अस्ति। अऋणी इत्यस्य को अर्थः? ऋणाभाववान् इत्यर्थः। अस्य ऋणं नास्ति इत्यर्थः। ऋणम् अस्य नास्ति किमपि, अतः सः ऋणाभाववान् पुरुषः अऋणी। स्वल्पे अर्थे, स्वल्पार्थे कथं भवति? अबाला, अबाला इयं, सोरि अबला, क्षम्यताम्, अबला इयं। बलम् अस्य न विद्यते, अतः अबला। स्वल्प अथवा न विद्यते इति न, स्वल्पं विद्यते इत्यर्थः। सर्वथा निराकरणं न करोति। ईषदर्थे स्वल्पार्थे, ईषदर्थे तदेव ईषदर्थे स्वल्पार्थे ईषद्बलम् अस्य वर्तते।
अतः अबला। प्रतिषेधे च अविप्र इव भाषसे। अविप्र इव भाषसे इत्यस्य को अर्थः? विप्रवत् न भाषसे इत्यर्थः प्रतिषेधे। अत्र समासः न कृतः, एतत् नञ् समासः इति न मन्तव्यम्। अविप्र इव भाषसे, विप्र इव अभाषसे इत्यर्थः, न भाषसे। विप्रवन् न ब्रूते, ब्रूषे इत्यर्थः। अनुकम्पायाम् अबालोऽयम्, तत्र ध्वनिः वक्तव्यः। इदानीं यथा मया उच्यते तथा वदामश्चेत् तर्हि तत्र अनुकम्पा न प्रदर्शिता भवति। बालोऽयम् एवं यदि वदामश्चेत् तर्हि तत्र अनुकम्पा। बालोऽयं। भर्त्सने अपेहि, दूरं गच्छ इति भर्त्सनं यदा भवति तदा तत्रापि अकारः प्रयुज्यते। एवम् अकारस्य निपातस्य बहुत्र प्रयोगः, बहुषु अर्थेषु प्रयोगः वर्तते। नाटकेषु भर्त्सने का अर्थ? भर्त्सनं तर्जनं, डांटना। अच्छा, हाँ हाँ हाँ। एवं च बहुषु अर्थेषु अ इति निपातस्य प्रयोगः दृश्यते। एवमेव इ इन्द्रं पश्य इति उदाहरणं प्रदर्शितम्। अपेहि इत्यस्य को अर्थः? भर्त्सयति इत्यर्थः। अपगच्छ, अपगच्छ इत्यस्मिन् अर्थे हे अपगच्छ इति वक्तव्यम्। अपगच्छ इत्यस्य भर्त्सने अपगच्छ, भर्त्सयन् यदि अपसरति यं कमपि पुरुषं अपसारयति वा अपसरति वा तदा अ इति शब्दस्य प्रयोगः क्रियते, निपातस्य अ इति निपातस्य प्रयोगः क्रियते। भर्त्सनम् अत्र अर्थः। इ इन्द्रं पश्य, अत्र इ इति शब्दस्य अनुकम्पा अर्थः। इ इन्द्रं पश्य, तत्रापि प्रौढमनोरमायां किमुक्तं? सम्बोधनजुगुप्सा विस्मयेषु इति उक्तम्। इ इति निपातस्य एते अर्थाः इति, सम्बोधनं, जुगुप्सा, विस्मयम् इति। एवमेव वाचस्पति ग्रन्थे किमुक्तं? भेदरोषोक्ति निराकरण मद निन्दादयोपि अस्य अर्थत्वेन निर्दिष्टाः इति वाचस्पत्ये उक्तं वर्तते। खेदे परुषोक्तौ अपकृतौ नाम द्रोहे, द्रोहकरणम्, अनुकम्पने च इति वाङ्मयार्णवे ग्रन्थे उक्तं वर्तते। इ इति शब्दस्य एते अर्थाः इति। अत्र तावत् इ इन्द्रं पश्य इति अनुकम्पायां प्रदर्शितम्। इन्द्रं पश्य इति, इन्द्रं पश्यतु इति अनुकम्पायाम्। इन्द्रः कथं शिथिलः जातः अथवा अशक्तो जातः, इन्द्रं पश्य, एकवारम् इन्द्रं पश्य इति अनुकम्पायाम् इन्द्रदर्शनम्। इ इन्द्रं पश्य इति। भवतु वा? अवगतं वा? एवमेव उत्तिष्ठ इति उदाहरणं प्रदर्शितं। तत्र उ इत्यस्य इन्द्रम् इत्यत्र का अर्थः? कः अर्थः महोदय? अनुकम्पा, सिम्पति। एवं उत्तिष्ठ इत्यत्र अवधारणं। वितर्क संबोधन पदपूर्ण पादपूर्ण रोषोक्तौ अनुकंपा प्रश्न अंगीकार नियोगादयोप्यर्थाः तत्र निर्दिष्टाः इति तत्र अव्ययकोशे एतत् सर्वं सङ्गृहीतं मया। तत्र अ इत्यस्य ये अर्थाः निर्दिष्टाः, एवं उ इत्यस्य अवधारणो अर्थः तत्र व्यक्तो वर्तते, तत्र व्यक्तरूपेण तत्र निर्दिष्टो वर्तते। उत्तिष्ठ इत्यस्य को अर्थः? उत्तिष्ठतु इदानीम्, उत्तिष्ठतु एव इत्यर्थः। इदानीं भवता उत्थानं करणीयमेव, नान्या गतिः इत्यस्मिन् अर्थे अवधारणे उत्तिष्ठ। एवं च एतेपि अर्थाः तत्र
प्रदर्शिता नाम वितर्क संबोधन पादपूरणं पदपूरणं पादपूरणं च एवं रोषोक्तिः अनुकम्पा प्रश्ने अंगीकारार्थे नियोगादयः अपि अर्थाः तत्र निर्दिष्टाः भवन्ति। क्वचित् क्वचित् तथा तथा यथा सम्भवं तत्र उदाहरणानि अन्वेषणीयानि भवन्ति। अत्र तावत् अनेन सूत्रेण किं क्रियते इति चेत् उ इति निपातस्य प्रगृह्यसंज्ञा क्रियते। तेन उत्तिष्ठ इति उकारयोर्मध्ये प्रकृतिभावो भवति। अवगतं वा? आं महोदय। इदानीम् आ एवं न मन्यसे आ एवं किल तत् इति एतद् उदाहरणद्वयम् आ इत्यस्य आङ्वर्जितस्य इत्यस्य यत्र आङ् नास्ति नकारविशिष्टः यः आङ् नास्ति तादृशम् आकारम् अत्र उदाहरणत्वेन प्रदर्शयति। आ एवं न मन्यसे अत्र वाक्यमुदाहरति नाम पूर्वप्रक्रान्तस्य वाक्यस्य अन्यथात्वद्योतनाय आकारः प्रयुज्यते। नाम तत्र किमपि अन्यत् वाक्यम् उक्तं तस्य अर्थः अन्यथा स्वीकृतः। एकं वाक्यम् उक्तं वक्त्रा तत् तस्य अर्थः अन्यथा गृहीतः। पुनः तं सम्यक् कृत्वा ओहो एवं मन्यसे वा तत् वाक्यस्य उदाहरणम् आ एवं मन्यसे इति। पूर्वप्रक्रान्तस्य वाक्यस्य अन्यथात्वद्योतनाय आकारः प्रयुज्यते। पूर्वप्रक्रान्तं यद् वाक्यम् आसीत् तद् अन्यथा स्वीकृतं श्रोत्रा। तद् अवगतवान् अवबुद्धवान् वक्ता अनेन अन्यथा अर्थः स्वीकृतः इति। तदा वक्ता किं वदति? आ एवं मन्यसे, भवता अन्यथा गृहीतो वा स्वार्थः स वाक्यार्थः इति कृत्वा तत्र आ इति निपातस्य को अर्थः इति चेत् पूर्वप्रक्रान्तस्य वाक्यः पूर्वप्रक्रान्तं यद् वाक्यं वर्तते स एव अर्थः। तं वाक्यम् एवं मन्यसे वा इति, अथवा तद्वाक्यं क्षम्यतां तद्वाक्यम् एवं मन्यसे वा इत्यस्मिन् अर्थे आ इति। आ इत्यस्य वाक्यम् इत्यर्थः। अवगतं वा? आ इति निपातस्य पूर्वप्रक्रान्तं वाक्यम् इत्यर्थः। आ इति तद्वाक्यम् एवं मन्यसे वा, एवं मन्यसे इति। एवं स्मरणमपि भवति। स्मरणे अपि आकारः प्रयुज्यते। आ एवं किल तत् इति। स्मृतेः सूचकः आकारः प्रयुज्यते, ततः स्मृतः अर्थः निर्दिश्यते। आ इति आकारस्य आ इति योऽयम् आकारः वर्तते, तत्र आकारः स्मृतेः सूचकः। स्मृतम् अनेन इति स्मृतेः सूचनम् आकारः, स्मृतेः सूचकः आकारः। तदनन्तरम् आकारस्य अनन्तरं यद् वाक्यं भवति तत् यत् स्मृतम् अनेन तत् प्रदर्श्यते। आकारम् उच्चार्य यत् स्मृतं स्मृतः अर्थः इदानीं वाक्यरूपेण निर्दिशति। एवं किल तत्, एवं किल तत् इति स्मृतः अर्थः। आ इति स्मरणम्, एवं किल तत् इति स्मृतवान् सः, तद् शब्देन उच्चारयति एवं किल तत् इति। तत्र आ इति पदस्य, आ इति निपातस्य स्मृतिः अथवा स्मरणम् अर्थः। अवगतं वा? स्मृतेः सूचकः आकारः प्रयुज्यते, ततः आकारस्य अनन्तरं किं भवति? स्मृतः यो अर्थः, स्मृतो अर्थः निर्दिश्यते। एवं किल तत् इति। अवगतं वा? अत्र एतद् आकारः आङ् वा आ वा महोदय? केवलम् आ, केवलम् आ। अतः अत्र प्रकृतिभावः भवति। आङ् इत्यस्य वाक्ये निपातसंज्ञा आङ् वर्जितस्य खलु, आङ् वर्जितस्य आकारस्य, आङ् वर्जितस्य आकारस्य
निपातसंज्ञा भवति। अयम् आकारः आङ्वर्जितः, ङित् नास्ति। अयं ङित् नास्ति। कुत्र कुत्र ङित् भवति तर्हि अत्र पश्यन्तु। आकारो अत्र ङिद्विशिष्टः उपात्तः, प्रयोगे च न क्वचित् श्रूयते इति अर्थवशेन ङित्वा ङित्वे व्यवस्थापयति। आकारस्य ङित्वम् अकित्वं च अङित्वं च अर्थे व्यवस्थापयति, अर्थवशेन व्यवस्थापयति। स श्लोकः वर्तते, सर्वैः स्मृतः एव वर्तते अयं श्लोकः। ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातं ङितं विद्यात् वाक्यस्मरणयोः अङित् इति। ईषदर्थे क्रियायोगे मर्यादा अभिविधौ च यः एतम् आतं ङितं विद्यात् वाक्यस्मरणयोः अङित्। येषु अर्थेषु ईषदर्थे क्रियायोगे च अर्थे मर्यादायाम् अभिविधौ च आकारं ङितं विद्यात्, ङितं भावयेत्। येषु अर्थेषु योऽयम् आकारः विद्यते ईषदर्थे आ उष्णं, किञ्चिदुष्णम् अथवा अल्पोष्णम् इत्यस्मिन् अर्थे आ उष्णं, तत्र आकारः ङिद्वर्तते, अतः अत्र निपातसंज्ञा न भवति, ओष्णम् इति भवति तत्र रूपम्। आ उष्णम् ओष्णम्। क्रियायोगे, क्रियायोगे नाम क्रियापदस्य योगे इत्यर्थः। धातुयोगे उपसर्गसंज्ञा यदा भवति तत्रापि किं भवति, आ इत्यस्य प्रकृतिभावः नैव भवति। अ प्लस् एति इतः, इतः इति द्विवचनम्, आ इतः एतः इत्येव रूपम्। एति इतः यन्ति इति रूपं खलु, ईगतौ इति धातोः, एति इतः यन्ति। तत्र द्विवचनस्य इतः इति शब्दस्य आङ् योगे अथवा आयोगे किं भवति, आ इति उपसर्गयोगे एतः इति रूपं भवति। गुणः भवति, गुणः भवत्येव, तत्र प्रकृतिभावः नैव भवति क्रियायोगे। मर्यादायाम् अभिविधौ च किं भवति, प्रकृतिभावः नैव भवति। मर्यादा इत्युक्ते सीमा, अवधिः इत्यर्थः, बौण्ड्री। तं विना भवति इत्युक्ते आ बेङ्गलूरु इति वदामश्चेत् तर्हि को अर्थः मर्यादायाम्, इति वा? हिमालयम्। हिमालयम् इत्यस्य को अर्थः, हिमालयात् प्राक् इत्यर्थः। हिमालयं नाम हिमालयं विना हिमालयस्य सीमापर्यन्तम् इत्यर्थः। अभिविधौ किं भवति, तदपि परिगृहीतं भवति। आहिमालयं वृष्टो देवः इत्यस्य को अर्थः, हिमालयमपि, हिमालये अपि वर्षणं जातम् इत्यर्थः। हिमालयं विहाय वर्षणं जातं मर्यादायां, हिमालयम् अभिव्याप्य वृष्टिः जाता इति आहिमालयं वृष्टो देवः। मर्यादायाम् अभिविधौ च अयम् आकारः विद्यते। येषु सर्वेषु अर्थेषु ङितं विद्यात्, ङितं भावयेत्, आकारः ङिदस्ति इति मन्तव्यम्। तदनन्तरं वाक्ये स्मरणे च अङित् भवति। वाक्ये च आकारः वर्तते, स्मरणे च आकारः वर्तते, उभयत्रापि आकारः ङित् नास्ति इति मन्तव्यम्। इत्युक्ते तत्र प्रकृतिभावः अस्ति इत्यर्थः। वाक्यस्य उदाहरणं, स्मरणस्य च उदाहरणम् इदानीं प्रदर्शितं। वाक्यस्मरणयोरङित्, ङित् नास्ति, अनाङ् भवति। अनाङ् अस्ति इति कारणेन किं भवति, तत्र प्रगृह्यसंज्ञा भवति। वाक्ये उदाहरति आ एवं न मन्यसे इति, स्मरणे च उदाहरति आ एवं किल तत् इति। अवगतं वा? आं महोदय। प्रत्युदाहरणं पश्यामः। निपात इति किम्, एकाच् अनाङ् इति एतावदेव सूत्रं भवतु। किमर्थं निपातः इति, निपातविशिष्टस्य एकाचः अथवा एकाचः प्रगृह्यसंज्ञा किमर्थं क्रियते, केवलम् एकाचः, एकश्चासौ अच्छ तस्य प्रगृह्यसंज्ञा भवतु इति किमर्थं न शास्ति भवान् इति चेत्
तर्हि अर्थवत्ता निपात एकाजनाङ् इति निपातशब्दस्य अभावे एकाजरूपस्य सर्वस्यापि किं स्यात् प्रगृह्यसंज्ञा स्यात् सार्थकस्य निरर्थकस्य इति सर्वस्य तदा किं भवति अर्थवतः अकारस्य अनर्थकस्य अकारस्य च ग्रहणं स्यात् तदा अर्थवद्ग्रहणे न अनर्थकस्य इति परिभाषाबलात् सार्थकानाम् अकाराणां ग्रहणं भवति सार्थकोऽयम् अकारः वर्तते कुत्र चकार इत्यत्र चकार चक्रतुः चक्रुः चकृथ चक्रथुः चक्र चकार चकर चक्रिव चक्रिम इति कृ इति धातोः लिट्लकारस्य इदं रूपं चकार इति स्मर्यते वा सर्वैः चकार चक्रतुः चक्रुः इति कृ धातोः लिट्लकारस्य रूपं तत्र चकार इत्यत्र तत्र प्रथमपुरुषस्य एकवचनं तत्र कः प्रत्ययः तिप् तस्य स्थाने नल् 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 इत्यत्र नकारलकारो लुप्येते खलु नकारलकारो लुप्येते अकारः एकः अवशिष्यते अवशिष्टोऽयम् अकारः इदानीं सार्थको वा निरर्थको वा योऽयम् अकारः शिष्यते नलः स अकारः सार्थकः अस्ति वा निरर्थकः अस्ति वा निरर्थकः खलु सार्थकः खलु प्रथमपुरुषं वक्ति एकवचनं वक्ति कालं वक्ति कालविशेषं वक्ति सर्वं वक्ति अयम् अर्थवान् अकारः इदानीम् अ इति सार्थकः अकारः वर्तते अन्यत्र कुत्रापि अयोन् इत्यत्र अकारः निरर्थकः वर्तते अ इ उ इति एतेषां वर्णानां तत्र अयोन् अयोन् दृक् एवोङ् अयौच् इति तत्र वर्णानां निर्देशः कृतः वर्तते तत्र विद्यमानः अकारः किं वक्ति अ इत्यस्य को अर्थः सम्बोधनमर्थो वा अनुकम्पार्थः वा को अर्थः तस्य निरर्थकः खलु अयोन् इत्यत्र अकारः ध्वनिमात्रं सूचयति अ इति इत्यत्र ध्वनिः भवति तस्य अच्संज्ञा वा किमपि अण्संज्ञा वा किमपि वक्तव्यं भवति एवम् अयोन् इत्यत्र निरर्थकः अकारः वर्तते चकार इत्यत्र लन् प्रत्ययस्य लन् इति आदेशस्य अकारः वर्तते सः सार्थकः वर्तते इदानीं सार्थकनिरर्थकयोर्मध्ये कः ग्राह्यः एकः अकारः सार्थकः वर्तते अर्थवान् अकारः ग्राह्यो भवति सार्थकस्य अकारस्य ग्रहणे सति किं भवति चकार इत्यत्र योऽयम् अकारः वर्तते सः यदि अस्मिन् सूत्रे निपात इति शब्दः नास्ति निपातशब्दस्य अनुपादानं भवति अस्मिन् सूत्रे तर्हि एकाज् यः सार्थकः एकाज् भवति सः प्रगृह्यसंज्ञको भवति इति सूत्रार्थः जायते तदा किं भवति चकार इत्यत्र योऽयम् अकारः वर्तते अन्तिमः प्रत्ययरूपः अकारः सः प्रगृह्यसंज्ञको भवति तदनन्तरं किं भवति अत्र इति पदेन सह अस्य प्रकृतिभावः भवति अत्र इति पदे परे चकार इत्यत्र अकारस्य अत्र इति अकारस्य च अनयोर्मध्ये प्रकृतिभावः भवति प्रगृह्यसंज्ञा भवति तेन प्रकृतिभावोऽपि भवति चकारात्र इति सन्धिकार्यम् इष्यते अत्र सवर्णदीर्घसन्धिः इष्यते परन्तु तत् सन्धिकार्यं नैव प्राप्नोति अवगतं वा चकार अत्र एवं जहार अत्र हृ इति धातोः अपि तत्र जहार इति रूपम् अत्र येषां पार्श्वे इदं पुस्तकं वर्तते येषां तत् रत्ना पब्लिकेशन् पुस्तकं वर्तते वा यस्य कस्यचित् पार्श्वे न महोदय नास्ति वा यदि यस्य कस्यचित् पार्श्वे वर्तते तर्हि तत्र दोषः मुद्रणदोषः वर्तते कृपया समीक्रियताम्
तत्र एकारात्र इति उक्तं, तत्र एकारात्र इति सम्यक् नास्ति, जहार अत्र इति कर्तव्यं। तत्र जहार इति साधुपाठः, चकार अत्र एकारात्र इति अन्यथा मुद्रितं वर्तते, मुद्रणदोषः वर्तते तत्र। चकार अत्र इति एकमुदाहरणं, जहार अत्र इति जहारात्र इति अपरमुदाहरणम्। अवगतं वा? तदनन्तरम् एकाजिति किम्? एकाजिति शब्दस्य को नाम एकाजिति किमर्थमुपात्तं? निपात अनाङ् इति उच्यताम्। निपातः आङ्वर्जितः यः निपातः सः किं भवति? प्रगृह्यसंज्ञको भवति इति उच्यताम्। आङ्वर्जितस्य निपातस्य प्रगृह्यसंज्ञा भवति। किमर्थम् एकाजिति उपादानम् इति चेत् तत्र एकाजिति किं? प्राग्नजे वाचमीरज इति एकम् उदाहरणं। तत्र प्र अग्नजे इति उदाहरणं वर्तते। प्र प्लस् अग्नि, प्राग्नि इति भवति तत्र। यदि अत्र एकाज् इति पदं नास्ति चेत् तर्हि आङ्वर्जितानां निपातानां सर्वेषां निपातानां किं भवति? प्रगृह्यसंज्ञा प्राप्नोति। एवं वा? आङ्वर्जितानां निपातानां प्रपरा अपसम् अनोबनिस् निर्दुस् दुर्वि आङ्नि अधि अपि अतिसु इति एतेषां सर्वेषां तत्र आङ्वर्जितस्य आङ्वर्जितानां प्रादीनाम् अथवा निपातानां किं भवति? प्रगृह्यसंज्ञा भवति। तेन प्र इत्यस्यापि प्रगृह्यसंज्ञा प्राप्नोति। तेन प्राग्नये इति निर्देशः नैव भवति। अवगतं वा? अग्रे अनाङ् इति किमर्थं? निपात एकाच् इत्येव वस्तुसूत्रं। किमर्थम् अनाङ् इति चेत् तत्र उच्यते आ उदकान्तात् ओदकान्तात्। आ उदकान्तात् इत्यस्य स्थाने ओदकान्तात् इति रूपं भवति। अत्रैव प्रगृह्यसंज्ञा मास्तु, अन्यत्र प्रगृह्यसंज्ञा इष्यते। वाक्ये स्मरणे च प्रगृह्यसंज्ञा इष्यते। यत्र यत्र आङ् वर्तते तत्र प्रगृह्यसंज्ञा इष्यते। यत्र आङ् नास्ति, ङित् नास्ति आकारः, तत्र क्षम्यताम्, अन्यथा उक्तं। यत्र आङ् नास्ति तत्र प्रगृह्यसंज्ञा इष्यते। यत्र आकारः ङित् अस्ति तत्र प्रगृह्यसंज्ञा निष्यते। तेन आ उदकान्तात् इत्यत्र ओदकान्तात् इति रूपं भवति। यथा पूर्वमपि व्याख्यातं वर्तते। आकारः अत्र ङिद्विशिष्टः उपात्तः। निपात एकाज् अनाङ् इति नकारसहितः आकारः निर्दिश्यते सूत्रे। तस्य प्रयोगे क्वचिदपि तत्र ङकारस्य श्रवणं न भवति। प्रयोगे न च क्वचित् श्रूयते। अर्थवशेन ङित्व अङित्वे व्यवस्थापयति। आकारस्य ङित्वम् आकारस्य अङित्वं कुत्र कुत्र भवति? आकारः ङित् आकारः अङित् इति चेत् ईषदर्थे क्रियायोगे मर्यादा अभिविधौ तजः एतम् आर्तं ङितं विद्यात् वाक्यस्मरणयोः अङित् इति। एकैकशः पश्यामः। ईषदर्थे आकारः किं भवति? ईषदर्थे आकारः ङित् भवति। एतमादं ङितं विद्यात्। ईषदर्थे उदाहरणम् आ उष्णम्। आ प्लस् उष्णं किं भवति रूपं तस्य? ओष्णम् इति रूपं भवति। क्रियायोगे आ इहि एहि। मर्यादायां मर्यादा इत्युक्ते अवधिः, सीमा। आ उदकान्तात् ओदकान्तात् उदकपर्यन्तम् इत्यर्थः। उदकपर्यन्तं सीमा वर्तते। अस्य देशस्य सीमा कियत् पर्यन्तं वर्तते इति चेत् आ ओदकान्तात् इति वचनम्। उदकस्य पर्यन्तं यावत् पर्यन्तं नदी न प्राप्नोति तावत् पर्यन्तं वर्तते। इत्युक्ते नदी अस्य देशस्य सीमा मध्ये नास्ति। नदी पात्रं यत्र अस्ति तत् सीमा पर्यन्तं नदी अस्मिन् सन्निविष्टा न भवति, अथवा उदकम् अस्मिन् सन्निविष्टो न भवति इति, सन्निविष्टं न भवति इति आ उदकान्तात्।
ऊदकान्तात् एवम् अभिव्याप्तिः आ अहिच्छत्रात् आहिच्छत्रात् अत्र तावत् अहिच्छत्रम् अभिव्याप्य तमपि परिगृह्य भवति आ अहिच्छत्रम् आहिच्छत्रम् इति अत्र येषु अर्थेषु आतं ङितं विद्यात् ङित् अस्ति आकारः ङित् अस्ति अतः अत्र प्रगृह्यसंज्ञा न भवति वाक्ये स्मरणे च ङित् अस्ति वाक्यस्मरणे अङित् क्षम्यतां वाक्ये स्मरणे च ङित् नास्ति अतः तत्र प्रगृह्यसंज्ञा भवति अवगतं वा आं महोदय एतत् सूत्रं समाप्तम् इदानीं निपात एकाजनाङ् आङ्वर्जितस्य निपातस्य किं भवति एकाज्रूपस्य निपातस्य प्रगृह्यसंज्ञा भवति इति इदानीम् अपरं सूत्रं निपात एकाजनाङ् ओत् इति किं किम् अनुवर्तते प्रगृह्यम् इति अनुवर्तते निपातः इति अनुवर्तते ओत् निपातः प्रगृह्यम् सूत्रार्थः किं भवति ओत् निपातः प्रगृह्यम् निपात इति पदस्य ओत् इति विशेषणम् ओत् निपातः इत्युक्ते कीदृशो निपातः ओत् निपातः ओकारान्तो निपातः इत्यर्थः कथम् ओकारान्तत्वं सम्पन्नं येन विधिस्तदन्तस्य सत्यं साधु येन विधिस्तदन्तस्य इति नियमात् ओदन्तो निपातः इति सूत्रार्थः भवति ओत् निपातः ओदन्तो निपातः इत्यर्थः ओकारान्तस्य निपातस्य किं भवति प्रगृह्यसंज्ञा भवति किमर्थमिदम् आरब्धम् इदानीं पूर्वस्मात् सूत्रात् प्राप्तं नासीत् वा तत्र एकाच् इति सत्यम् एकाज् इत्युक्तम् अत्र ओदन्तत्वं नाम अत्र एकाज नास्ति कर्मधारे रूपः एकाज नास्ति इत्यर्थः अत्र अनेके अचः सन्ति अथवा अन्यदपि किमपि वर्तते इति ओदन्तत्वं सूचयति ओदन्तत्वं किं सूचयति अत्र इति चेत् पूर्वस्मिन् सूत्रे केवलः ओकाररूपः नाम एकाज्रूपः निर्दिष्टः अत्र एकाच् अस्मिन् सूत्रे एकाच् इति पदं नानुवर्तते ओत् इति उक्तमेव तस्य ओदन्तत्वं किं सूचयति चेत् अत्र ओकाररूपः नास्ति अपि तु ओदन्तरूपः इति चेत् पूर्वस्मात् सूत्रात् निपातसंज्ञा या विहिता तद् यत्र अप्राप्ता प्रगृह्यसंज्ञा सा अत्र विधीयते निपातः इति वर्तते तस्य ओकारेण तदन्तविधिः ओदन्तो यो निपातः स प्रगृह्यसंज्ञको भवति प्रगृह्यसंज्ञो भवति उदाहरणं किम् आहो इति उताहो इति आहो इति अथवा उताहो इति एतत् ओकारान्तो निपातः आहो उताहो इति को अर्थः तस्य आहो उताहो इत्यनयोः प्रेरणा वा अहो इत्यस्य वा आहो बाहु पश्यामः एकं निमिषम् आहो वितर्क यद्यदर्थयोः यद्यर्थे वितर्के च अर्थे यदि इत्यस्मिन् अर्थे वितर्के च अर्थे आहो शब्दस्य प्रयोगः भवति वितर्के आहो पुरुषः इत्यस्य को अर्थः किम् अयं पुरुषो वा इत्यस्मिन् अर्थे आहो पुरुषः इत्युक्ते अयं पुरुषो वा नाम आहो पुरुषमात्रकम् इदं भवति आहो पुरुषमात्रमिदं भवति इति बहुत्र भवति वितर्के एवं भवति नाम भवन्तः क्षेत्रेषु यथा पक्षिवारणार्थम् एकः आहुपुरुषः तिष्ठति तत्र पुरुषरूपाकृतिः कश्चित्
तृणस्यैव Scarecrow. पुरुषाकृतिं कृत्वा तृणं पुरुषाकृतिं कृत्वा तत्र स्थापयन्ति जनाः Scarecrow. पक्षिवारणार्थं तत्र तस्य दूरात् दृष्ट्वा तं दूरात् दृष्ट्वा पुरुषः एकः कश्चित् वदेत् अयं पुरुषो वा इति तत्र आहो पुरुषः इति किं पुरुषो वा इत्यस्मिन् अर्थे आहो पुरुषः इति प्रयोगः वितर्के स्थाणुरयम् आहो पुरुषः स्थाणुरयम् आहो पुरुषः किमयं स्थाणुः अथवा पुरुषः स्थाणुरयम् आहो पुरुषः इति एवं वितर्के आहो शब्दस्य प्रयोगः अवगतं वा गीतायाम् एकः श्लोकः अस्ति उच्यताम् ये शास्त्रविधिम् उत्सृज्य यजन्ते श्रद्धयान्विता तेषां निष्ठा तु का कृष्ण सत्त्वम् आहो रजस्तमः तत् सत्वम् आहु आहु इति वर्तते वा सत्वम् आहो इति वर्तते सत्त्वम् आहो रजस्तमः ओ तस्य सत्वम् आहो रजः तमः एवं वितर्के स्यात् एवम् इदमेकम् उदाहरणम् एवमेव उताहो इति शब्दस्य एकनिमिषम् उताहो 17 अध्याये अस्ति सः श्लोकः आम् उत प्लस आहो इति एतद् समुदायस्य समुदितं रूपं तस्य तत्र निपातद्वयं वर्तते तत्र उत प्लस आहो उताहो इति आहो इति सम्प्रोक्तं परिप्रश्नविचारयोः इति मेदिनीकारः सम्प्रोक्ते इति सम्प्रोक्तं परिप्रश्नविचारयोः परिप्रश्ने विचारे च अर्थे उताहो इति शब्दस्य उत प्लस आहो इति एतत् समुदितमपि निपातद्वयं वर्तते तत्र अस्य उताहो शब्दस्य परिप्रश्नरूपः अर्थः अथवा विचारणम् इत्यपि अर्थः गौरयम् उताहो गवयः अयं गौः अथवा उताहो गवयः तत्र उत्तरभारते नीलगाय इति एकः प्राणिर्वर्तते तत्र गोसादृश्यं तस्य सर्वं वर्तते परन्तु तत् तत्र किम् उच्यते तत्र तस्य पालनं न भवति गृहेषु गवां पालनं यथा भवति तथा पालनं तस्य न भवति नीलगाय इत्यस्य पालनं तथा न भवति एवं वन्यः तत्र न भवति वा महोदय दक्षिणभारते न भवति वा दक्षिणभारते तथा अत्र नास्ति दक्षिणभारते नास्ति उत्तरभारते नीलगाय दृश्यते तत्र अत्र नास्ति अस्य गवयः इति अस्यैव नीलगाय इत्यस्य गवयः इति शब्दप्रयोगः तस्य नाम अयं गौः वा गवयो वा इति वितर्के अथवा सम्प्रश्ने विचारे किं भवति उताहो शब्दस्य प्रयोगः भवति गौरयम् उताहो गवयः इति महाभारते एकं वाक्यं वर्तते यक्षी वा राक्षसी वा त्वम् उताहो असि सुरांगना इति यक्षी वा राक्षसी वा त्वम् उताहोसि सुरांगना उताहो असि उताहो असि सुरांगना एवं ओदन्तस्य ओकारान्तस्य निपातस्य किं भवति प्रगृह्यसंज्ञा भवति अवगतं वा ओकारान्तस्य निपातस्य प्रगृह्यसंज्ञा भवति पूर्वस्मात् सूत्रात् अप्राप्तस्य अत्र विधानं भवति
सम्बुद्धौ शाकल्यस्य तावनार्षे इति तृतीयं सूत्रम्। अत्र ओत् इति वर्तते, ओत् इति वर्तते, निपातः इति निवृत्तं, प्रगृह्यम् इति तु अनुवर्तते। सम्बुद्धिनिमित्तो यो ओकारः, सम्बुद्धौ इति सप्तमी विभक्तिः, शाकल्यस्य मतेन, शाकल्यस्य इति षष्ठी, इतौ अनार्षे। इतौ शब्दस्य को अर्थः? इति शब्दे परे इत्यर्थः। इति शब्दस्य सप्तमी विभक्तिः इतौ। मति शब्दस्य यथा मतौ इति भवति, एवं इति शब्दस्य इतौ अनार्षे, इतौ अनार्षे, अनार्षे इतौ, इतौ इति शब्दस्य विशेषणम् अनार्षे इति। सम्बुद्धिनिमित्तो यः ओकारः सः शाकल्यस्य आचार्यस्य मतेन प्रगृह्यसंज्ञो भवति कदा? इति शब्दे अनार्षे अवैदिके परतः। इति शब्दः यदा अनार्षः भवति, नाम वेदे अनुक्तस्य अथवा वेदे अनिर्दिष्टस्य इति शब्दस्य अवैदिके प्रयुक्तस्य इति शब्दस्य परे किं भवति? इति शब्दे अवैदिके इति शब्दे परे ओकारान्त सम्बुद्धिनिमित्तकः यः ओकारः भवति तस्य प्रगृह्यसंज्ञा भवति। कोऽयम् अनार्षः इति नाम इति चेत् पदकाराः यदा पदं विभज्य पाठं कुर्वन्ति तदा इति शब्दं प्रयुङ्क्ते। यथा गतकक्षायामपि एवम् आगतम् आसीत् खलु। अस्य उदाहरणार्थम् एकैकं पदं यदा श्लोके उक्तानां पदानां यथा एकैकशः विवरणं कुर्मः तदा एकैकस्य शब्दस्य अनन्तरम् इति एवं कृत्वा तस्य व्याख्यानं क्रियते। पदशः यदा व्याख्यानं क्रियते तदा इति शब्दस्य प्रयोगः भवति। पदपाठे वा क्रमपाठे वा इति सर्वत्र एवं भवति। तत्र एकैकस्य पदस्य यदा उपयोगः अथवा पाठे उपयोगः भवति तदा इतिकरणं कुर्वन्ति पदकाराः। अयम् इति पदं कस्य इदम् इति चेत् पदकाराणां। वेदे तथा नास्ति खलु। अग्निमीळे पुरोहितं यज्ञस्य देवं ऋत्विजम् इत्येव अस्ति। परन्तु ये पदकाराः तं पाठे प्रयुङ्क्ते तदा अग्निम् इति ईळे इति एवं कृत्वा इति शब्दम् एकैकस्य शब्दस्य अनन्तरं प्रयुज्य ते व्याख्यानं कुर्वन्ति अथवा पाठं कुर्वन्ति। अयम् इति पदम् अथवा इदम् इति पदं क्षम्यताम्, इदम् इति पदम् अनार्षं भवति, ऋषिप्रोक्तं नास्ति अथवा वेदे उक्तं नास्ति, अनार्षं भवति। अस्मिन् इति पदे, अस्मिन् इति शब्दे परे किं भवति? यदि ओकारान्तः अथवा सम्बुद्धिनिमित्तकः यः ओकारः भवति, सम्बुद्धिम् आश्रित्य यत्र ओकारः भवति तत्र अथवा तस्य किं भवति? प्रगृह्यसंज्ञा भवति इति सूत्रार्थः। ओत् इति वर्तते, सम्बुद्धिनिमित्तः यः ओकारः सः शाकल्यस्य आचार्यस्य मतेन प्रगृह्यसंज्ञो भवति इति। प्रगृह्यसंज्ञो भवति इति शब्दे अनार्षे अवैदिके परतः। उदाहरणं वायो इति, वायविति इति। वायो इति एकं पदं वर्तते, एकं पदं वर्तते कुत्र? वेदे। तं तथैव अनुकरणं कृत्वा पदकाराः वायो इति वदन्ति। तत्र वायो इति इत्यत्र अयम् ओकारः कीदृशः इति चेत् अयम् ओकारः सम्बुद्धिनिमित्तकः। कथं सम्बुद्धिनिमित्तकः? पदं किम् आसीत्? वायु इति पदं। वायु इति पदस्य सम्बुद्धौ परतः किं भवति? गुणो भवति। केन सूत्रेण? हे वायो कथं भवति? वायुशब्दस्य सम्बुद्धौ एकवचने हे वायो, हे वायु, हे वायवः इति रूपं खलु। वायो इति कथं भवति? चिन्ता मास्तु। ह्रस्वस्य गुणः इति एकं सूत्रं वर्तते। ह्रस्वस्य गुणः इति। सु औ जस् इति प्रथमा विभक्तेः एकम् अपरं नाम वर्तते, सम्बोधनम् इति।
वर्तते वा? सम्बोधनम् इति संज्ञा कस्मात् सूत्रात् भवति? एकवचनं सम्बुद्धिः। न न न एकवचनं सम्बन्धेन तस्मात् एङ् ह्रस्वात् सम्बुद्धेः। न तदपि न तदपि न। अच्छा तत्र सम्बोधनम् इति संज्ञा कस्य केन सूत्रेण भवति? सम्बोधनम् इति संज्ञा सम्बोधनं सु औजस् इति एतेषां त्रयाणां प्रत्ययानां सम्बोधनम् इति संज्ञा केन सूत्रेण भवति? सम्बोधनमिति संज्ञा नास्ति वस्तुतः, परन्तु सम्बोधने अपि अर्थे इयं प्रथमा विभक्तिः प्रयुज्यते इत्यर्थः वर्तते। सम्बोधने च इति सूत्रं। सम्बोधने च सम्बोधने च इति सूत्रं वर्तते। सम्बोधनम् इति संज्ञा नास्ति। बहुभिः तत्र बहूनामयं मनसि बहु किमस्ति तत्र शङ्का वर्तते, अथवा शङ्का न तत् अन्यथा गृहीतं वर्तते। सम्बोधनम् इति काचित् संज्ञा स्यात् इति। वस्तुतः संज्ञा नास्ति तत्र। सम्बोधनम् इति संज्ञा नास्ति। सम्बोधनेऽपि अर्थे प्रथमा विभक्तिः भवति इति अर्थः। तत्र प्रथमा विभक्तिः कस्मात् सूत्रात् भवति? प्रातिपदिकार्थ लिंगपरिमाण वचनमात्रे प्रथमा। तस्य अनन्तरं सूत्रं वर्तते सम्बोधने च इति। तस्मात् अनन्तरम् इदं सूत्रं प्रातिपदिकार्थ लिंगपरिमाण वचनमात्रे प्रथमा सम्बोधने च। सम्बोधने च अर्थे प्रथमा विभक्तिर्भवति इत्यर्थः। तत्र एकवचनस्य सम्बुद्धिः इति संज्ञा भवति। सम्बोधने अर्थे विहितस्य एकवचनस्य सम्बुद्धिः इति संज्ञा भवति। सम्बोधने सु औजस्, तत्र सु इत्यस्य सम्बुद्धि इति संज्ञा। अवगतं वा? इदानीम् अस्मिन् सम्बुद्धौ परतः किं भवति? गुणः भवति। कस्य भवति गुणः? ह्रस्वस्य, ह्रस्वान्तस्य अङ्गस्य गुणो भवति। इदानीं वायु इति अङ्गं, सु इति सम्बुद्धिः परे वर्तते। सम्बुद्धिपरकस्य ह्रस्वान्तस्य अङ्गस्य किं भवति? गुणो भवति। ह्रस्वस्य गुणः। कुत्र वर्तते इदं सूत्रं? ह्रस्वस्य गुणः सप्तमाध्यायस्य तृतीये पादे 7.3 मध्ये वर्तते। अन्ते अन्तस्य समीपं वर्तते। तत्र सम्बुद्धिः इति सम्बुद्धौ इति वर्तते, अनुवर्तते। पश्यन्तु 106 इस् सम्बुद्धौ च ह्रस्वस्य गुणः इति। सम्बुद्धौ एतत् सर्वं भवति। अम्बार्थकानां शब्दानां नदीसंज्ञकानां च शब्दानां किं भवति? ह्रस्वो भवति। हे नदी इति रूपं, हे अम्बा इति रूपं। तदनन्तरम् अम्बार्थनद्योर्ह्रस्वः, ह्रस्वस्य गुणः कदा? सम्बुद्धौ परतः। सम्बुद्धौ परतः ह्रस्वस्य गुणो भवति। वायु इति शब्दस्य सम्बुद्धौ परतः किं भवति? गुणो भवति। अयम् ओकारः वायो इति। वायो प्लस् सु, अस्य सु इति प्रत्ययस्य किं भवति? सम्बुद्धेः सकारस्य किं भवति? एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रम्। एङ् ह्रस्वात्, एङ् वर्णात् परस्य ह्रस्ववर्णाच्च परस्य किं भवति? सम्बुद्धेः सकारस्य लोपः भवति इति। एङ् ह्रस्वात् सम्बुद्धेः इति सूत्रम्। एतत् सूत्रं कुत्र वर्तते? षष्ठाध्यायस्य प्रथमे पादे। तत्र लोपः इति अनुवर्तते।
यदि शक्यते पश्यन्तु कृपया। लब्धं वा? एङ् ह्रस्वात् सम्बुद्धेः लोपो व्योर्वलि इति सूत्रम् अनुवर्तते तत्र। 60 लोपो व्योर्वलि 67 लोपो व्योर्वलि वेरप्रक्तस्य हव्याभ्यो दीर्घात्सुतिस्य प्रक्तं हल् एङ् एङ् ह्रस्वात् ह्रस्वात् सम्बुद्धे। सम्बुद्धेः इति। तस्मिन् एङ् ह्रस्वात् सम्बुद्धे इत्यत्र सूत्रे लोपः इति अनुवर्तते। एङ् ह्रस्वात् सम्बुद्धे इत्यस्मिन् सूत्रे एङ् अनन्तरं ह्रस्ववर्णः ह्रस्वसंज्ञकः वर्णः, तस्मात् परस्य सम्बुद्धेः सकारस्य लोपः भवति। इदानीं वायो सु इत्यस्य सकारस्य लोपः। तदनन्तरम् अयम् ओकारः, वायो इत्यत्र योऽयम् ओकारः वर्तते, स ओकारः किं स्वाभाविको वा अथवा नैमित्तिकः वा इति चेत् नैमित्तिकः। नैमित्तिक। किं निमित्तीकृत्य आगतः? सम्बुद्धिं निमित्तीकृत्य आगतः। सम्बुद्धिनिमित्तकः अयम् ओकारः। सम्बुद्धिः आसीत्, अतः इदानीम् ओकारः विद्यते, नो चेत् तत्र उकारः आसीत् पूर्वं। सम्बुद्धिनिमित्तकः अयम् ओकारः अस्ति वा एवम्? इदानीम् अस्य सम्बुद्धिनिमित्तकस्य ओकारस्य किं भवति? इति शब्दे परे, अनार्ष इति शब्दे परे निपात इति संज्ञा, प्रगृह्य संज्ञा भवति। वायो इति विकल्पेन भवति। शाकल्यस्य आचार्यस्य मते एवं भवति। अन्ये आचार्याः ये सन्ति ते सन्धिकार्यं कृत्वा प्रयुङ्क्ते। शाकल्याचार्यस्तावत् वायो इति पृथक् पृथक् एव उच्चारयति सः। तस्य ये शिष्याः ते सर्वे, शाकल्यस्य आचार्यस्य ये शिष्याः सन्ति ते सर्वे प्रकृतिभावं कृत्वा उच्चारयन्ति, पदपाठं कुर्वन्ति। शाकल्याचार्यं विहाय अन्ये आचार्याः ये सन्ति स्वशिष्यान् वायविति इति पाठयति। एवं च एतदुभयं साधु। शाकल्यस्य आचार्यस्य मते वायो इति, अन्येषाम् आचार्याणां मते वायविति इति एकं रूपं भवति। अवगतं वा? इधर ये एक प्रश्न है। जिसके निमित्त से एक वर्ण का कुछ परिणाम हुआ है, बाद में वही वर्ण वो निमित्त को हटा नहीं सकता। सन्निपात लक्षणो विधिनिमित्तं तद्विघातस्य इति परिभाषा। यानी सम्बुद्धिनिमित्तकः अयम् ओकारः, सम्बुद्धिं निमित्तीकृत्य ओकारः जातः। सोऽयम् ओकारः सम्बुद्धिमाश्रित्य निष्पन्नः, तमेव निमित्तं विहन्ति। तं सम्बुद्धिमेव लोपयति। एतद् असाधु इति खलु? एतद् असाधु इति। तर्हि इयं परिभाषा या वर्तते, सन्निपातलक्षणो विधिः अनिमित्तं तद्विघातस्य। सन्निपातलक्षणो विधिः इत्यस्य को अर्थः? सन्निपातः संयोगः, द्वयोः संयोगः सन्निपातः। अत्र कः सन्निपातः इति चेत् ह्रस्वस्य सम्बुद्धेश्च सन्निपातः वर्तते। उ इति ह्रस्वस्य, ह्रस्वान्तस्य अङ्गस्य सम्बुद्धेश्च सन्निपातः वर्तते। एवं सन्निपाते सति किं भवति? गुणो भवति। सन्निपातः निमित्तं यस्य, कस्य? गुणस्य। सन्निपातः ह्रस्वान्तस्य अङ्गस्य सम्बुद्धेश्च इति अनयोः मध्ये यः सन्निपातः वर्तते, परस्परम् उपवेशः अथवा सन्निवेशः, सः सन्निवेश एव निमित्तः वर्तते। कस्य? गुणस्य। ह्रस्वस्य गुणः इति सूत्रस्य। सन्निपातलक्षणः विधिः। अयम् ओकारः अथवा गुणः सन्निपातलक्षणः विधिः भवति। सन्निपातः एव निमित्तं, लक्षणम् इत्यस्य निमित्तं सन्निपातलक्षणो विधिः। सः तस्य सन्निपातस्य विघातको न भवति। सन्निपातलक्षणो विधिः अनिमित्तं, निमित्तं न भवति। कस्य?
तस्य विघातस्य सन्निपातलक्षणो विधिः अनिमित्तं तद्विघातस्य तद् कस्य सन्निपातस्यैव विघातस्य अयं विधिः अयं विधिः सन्निपातलक्षणः विधिः निमित्तो न भवति। इदानीम् ओकारं निमित्तीकृत्य उकारस्य ह्रस्वान्तस्य अङ्गस्य सम्बुद्धिः च क्षम्यतां सम्बुद्धौ परतः ह्रस्वान्तस्य अङ्गस्य गुणो भवति इति ह्रस्वान्तमङ्गं सम्बुद्धिः इति एतद् उभयं सन्निपातमासीत् ओकारस्य विधौ गुणविधौ। सोऽयं गुणः ओकारः एङ्रूपः अस्ति इति कारणेन तदेव निमित्तम् ओकार एव निमित्तं भवति सुलोपस्य कृते। तं सन्निपातम् एव विहन्ति। एतत् असाधु, एतत् न करणीयं। लोके अपि अयं व्यवहारः दूषितः। यम् आश्रित्य यं सन्निपातम् आश्रित्य अन्या विधिः भवति सा अथवा तद्विधिः तत् सन्निपातस्य विघातकः न स्यात् इति। हम जिसके आश्रय से हम आश्रित होकर किसी स्थान या कोई उपलब्धि को हम हासिल करते हैं, उस स्थान को पाकर हम उस सन्निपात को, उस आशय को हम उसको विहनन करने में वो असमर्थ होंगे या वो करना ठीक नहीं है। लोग यद्यपि करते हैं, ऐसा व्यवहार जो है वो दूषित है। तो परंतु इयं परिभाषा या वर्तते सा परिभाषा अनित्या वर्तते। सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति इयं परिभाषा अनित्या वर्तते। क्वचित् प्रवर्तते क्वचित् न प्रवर्तते। सर्वत्र वर्तते इति नियमः नास्ति। तदुदाहरणं नाम कथं ज्ञातमिदम् इति चेत् कष्टायक्रमणे इति सूत्रं वर्तते। कष्टायक्रमणे इति सूत्रं श्रुतं वा? कष्टायक्रमणे तृतीयाध्याये कष्टायक्रमणे इति। कष्टाय इति पदं कथं सिद्ध्यति? कष्टाय कष्टशब्दस्य चतुर्थी विभक्तिः खलु? चतुर्थी विभक्ति रामाय इतिवत्। रामाय इति कथं सिद्ध्यति? अथवा कष्टाय इति पदं कथं सिद्ध्यति? कष्ट इति पदम् इति प्रातिपदिकं, विभक्तिः का? ङे। तस्य कः आदेशः भवति? ङेर्यः। ङेर्यः इति सूत्रम्। ङेर्यः इति सूत्रं कदा प्रवर्तते? अकारान्तादङ्गादुत्तरस्य ङेः यकारादेशो भवति। अकारान्तम् अङ्गम् आश्रित्य अतः इति वर्तते। अतोभिस ऐस् इति सूत्रं तत्र सप्तमाध्यायस्य प्रथमे पादे इदं सर्वं वर्तते। अतोभिस ऐस् इति सूत्रं। तस्य अनन्तरमेव इदमपि सूत्रं तस्मिन्नेव प्रकरणे ङेर्यः इति सूत्रमपि वर्तते। तत्र अकारान्तादङ्गादुत्तरस्य अतः इति तत्र तप्रकरणमपि वर्तते। अतः अङ्गादुत्तरस्य अकारान्तादङ्गादुत्तरस्य ङेः चतुर्थे विभक्तेः ङेः यकारादेशो भवति इति। किं जातं? कष्ट ङे इत्यस्य स्थाने य इति भवति। कष्ट य इति। इदानीम् अस्मिन् यकारे परे किं भवति? अकारस्य दीर्घो भवति। केन सूत्रेण? अतो दीर्घो यञि सुपिच। अतो दीर्घो यञि सुपिच इति खलु? अतो दीर्घो यञि इति सूत्रेण अथवा तदनन्तरं सुपिच इति सूत्रम्। अतो दीर्घो यञि सुपिच। सुपिपरे किं भवति? यञादौ सुपिपरे किं भवति? यञादौ सुपिपरे अतोऽङ्गस्य दीर्घः स्यात्, अकारान्तस्य अङ्गस्य दीर्घो भवति। अयं ययादित्वं कथं सम्पन्नम्? अकारान्तस्य अंगस्य अकारांत अंग था, इस कारण ङे को यकारादेश हुआ और ये यकारादेश होकर ये ययादि हो गया। ययादि होता हुआ ये यकार ये उस अकारांत अंग को ही नष्ट कर रहा है दीर्घ करके, है ना? अत्र न स्यात् सन्निपातलक्षणो विधेः अनिमित्तं तद्विघातस्य इति। परन्तु सूत्रकारः निर्दिशति कष्टाय क्रमणे इति। कष्टाय इति पदं निर्दिशति। कष्टाय इति पदस्य निर्देशात् अत्र किं ज्ञायते इति चेत् इयं परिभाषा सन्निपातलक्षणो विधिर्निमित्तं तद्विघातस्य इति इयं परिभाषा अनित्या वर्तते।
सर्वत्र प्रवर्तते इति नास्ति, क्वचित् प्रवर्तते क्वचित् न प्रवर्तते। अत्र न प्रवृत्तं, वायो इत्यत्र न प्रवृत्तं, इयं परिभाषा, न प्रवृत्ता इयं परिभाषा। अवगतं वा? अवगतम्। एवं च वायो इति शाकल्यः, शाकल्याचार्यः, अन्ये आचार्याः तावत् वायविति इति रूपम्। वायो इति वायविति। विकल्पसम्पादनं तावत् मुख्यं प्रयोजनं, शाकल्यग्रहणं। शाकल्यग्रहणं किमर्थं करोति? नो चेत् नित्या इयं स्यात्, इयं संज्ञा नित्या स्यात्। शाकल्यग्रहणेन शाकल्यस्य आचार्यस्य मते एवम्, अन्येषाम् आचार्याणां मते अन्यथा इति। सम्बुद्धौ इति किमर्थं? शाकल्यस्येतावनार्षे इति एतावदेव सूत्रं किमर्थं नोक्तं सूत्रकारेण इति चेत्, अत्र गवित्ययमाः इति। गवित्ययमाः इत्यत्र गो इत्ययमाः। अत्र ओकारः साक्षात् निर्दिष्टः, स्वाभाविकः अयम् ओकारः गोशब्दे। गोशब्दे ओकारः न सम्बुद्धिनिमित्तकः, अपितु स्वाभाविकः। गो इति अयमाह, चाकल्यस्य वा अन्येषाम् आचार्याणां मते वा किं भवति? गो इति यत् स्वाभाविकं वर्तते, सम्बुद्धिनिमित्तकं नास्ति, तत्रापि इयं संज्ञा प्रवृत्ता स्यात् यदि सम्बुद्धौ इति नोक्तम्। यदि नोच्येत अत्र सम्बुद्धौ इति शब्दं सूत्रे नोच्येत सूत्रकारः, तदा ओकारस्य इतौ परतः किं भवति? शाकल्यस्य आचार्यस्य मतेन प्रगृह्यसंज्ञा भवति इति सूत्रार्थः स्यात्, अनार्षे इतौ परतः। तेन गो इति अयमाः इत्यत्रापि किं भवति? प्रगृह्यसंज्ञा प्राप्नोति। इष्यते वा इति चेत् नेष्यते, अतः सम्बुद्धौ इति कृतम्। अवगतं वा? अत्र अनुकार्य अनुकरणयोः भेदस्य अविवक्षितत्वात् असति अर्थवत्ते विभक्तिः न भवति। अत्र प्रश्नकारः प्रश्नं पृच्छति, एतत् तावत् अवधेयं, नाम पूर्वं तावत् प्रश्नकारः किं करोति? अत्र प्रश्नं पृच्छति, गो इति अयमाः इति भवता उच्यते, अत्र गोः इति विसर्गः स्यात् खलु? किमर्थं तत्र विभक्तिः नास्ति? कुतो अत्र न विभक्तिः नैव उच्चार्यते? गो इति एकः पुरुषः गो इति उच्चारितवान्, तस्य अनुकरणं करोति अन्यः। इदानीम् अनुकरणस्य कः अर्थः? अनुकार्यम् एव अर्थः। अनुकरणस्य अनुकार्यम् अर्थः सर्वत्र इयं व्यवस्था वर्तते। यत्र यत्र अनुकरणं भवति तस्य अनुकरणस्य कः अर्थः भवति इति चेत् अनुकार्यम् एव अर्थः भवति। एवं वा? अनुकरणम् अनुकार्यं यद् अनुक्रियते अथवा यस्य अनुकरणं क्रियते तस्य अनुकरणस्य कः अर्थः भवति इति चेत् अनुकार्यम् एव अर्थः भवति। उदाहरणार्थम् एकः गौः इति वदति, अथवा मास्तु गौः इति, गावी इति वदति, निरर्थकं पदमेकम् उच्चारयति, गावी इति। गौः इति शब्दस्य प्रयोगे गावी इति निरर्थकं पदम् उच्चारयति, अस्य अर्थः नास्ति, प्रसिद्ध अर्थः अथवा शास्त्रसम्मतो अर्थः नास्ति, तस्य शास्त्रसम्मतम् अर्थवत्वं तस्य गावी इति शब्दस्य नास्ति। लोके तस्य अर्थः स्यात्, लौकिके प्रयोगे तस्य अर्थः स्यात्, परन्तु शास्त्रीयम् अर्थवत्वं तस्य नास्ति गावी इत्यस्य। गो इति शब्दस्य प्रयोगसन्दर्भे एकः पुरुषः गावी इति शब्दम् उच्चारयति, तस्य किमपि अर्थः नास्ति, तस्य कोऽपि अर्थः शास्त्रीयः नास्ति, परन्तु तम् अन्यः कश्चित् अनुकरोति। अयं देवदत्तः गौः इति प्रयोक्तव्ये गावी इति प्रयुक्तवान् इति। इदानीं
अयं देवदत्तः गौः इति प्रयोक्तव्ये गावी इति प्रयुक्तवान् इति कश्चित् रमेशः अनुकरणं करोति। देवदत्तेन प्रयुक्तस्य गावी इति पदस्य अनुकरणम् अयं रमेशः करोति। अस्य रमेशोक्तस्य गावी इति पदस्य अर्थवत्ता अस्ति वा न वा? अस्ति वा न वा? एक बार इस हिंदी में बताएं। हिंदी में बताएंगे। देवदत्त जो है, देवदत्त जो था वो गौह शब्द के प्रयोग के संदर्भ में गावी इस शब्द का प्रयोग कर दिया। हाँ। जिस गावी पद का कोई अर्थवत्ता शास्त्रीय सम्मत कोई नहीं है। हाँ। शास्त्रीय सम्मत अर्थवत्ता उस शब्द का नहीं है, तो हाँ। गावी शब्द का कोई अर्थ नहीं है, देवदत्त ने उसका प्रयोग कर दिया। हाँ। उस देवदत्त से प्रयुक्त जो गावी शब्द जो था उसको रमेश जो एक और दूसरा लड़का था उसने उसका अनुकरण किया। ये जो देवदत्त है उसने गावी शब्द का प्रयोग कर दिया, गावी इस शब्द का प्रयोग कर दिया, ऐसे उसने कहा। रमेश ने देवदत्त के द्वारा प्रयुक्त जो गावी शब्द है उसका अनुकरण करते हुए देवदत्त ने गावी ऐसे कहा। अब रमेश के द्वारा जो अनुकरण किया गया जो गावी शब्द है इसका अर्थवत्ता है या नहीं? इसका क्या अर्थ है? गावी शब्द का है क्या अर्थ है इसका? अनुकरण। देवदत्त के द्वारा प्रयुक्त गावी शब्द ही अर्थ है। हाँ। है ना? हाँ। जो पहले जो निरर्थक जो गावी शब्द का प्रयोग कर दिया देवदत्त ने, वही शब्द इस दूसरे रमेश के द्वारा अनुकरण करते हुए रमेश के द्वारा जो प्रयुक्त गावी शब्द है उसका अर्थ है ना? हाँ, रमेश ने जो गावी शब्द का प्रयोग किया उस शब्द का क्या अर्थ है? तो वो यही अर्थ है जो देवदत्त के द्वारा शब्द का प्रयोग किया था, वो शब्द ही अर्थ है इसका। देवदत्तेन प्रयुक्तस्य गावी इति शब्द एव अर्थः कस्य? रमेशोक्तस्य अनुकरणस्य। इत्युक्ते अनुकरणस्य अनुकार्यम् अर्थो भवति। एतत्तु अनुकरणं। रमेशेन उक्तं यद् गावी इति पदं तत्तु अनुकरणं। कस्य अनुकरणं करोति? देवदत्तेन उक्तस्य गावी इति पदस्य अनुकरणं करोति। तर्हि देवदत्तेन उक्तं यद् गावी इति पदं तत् किं? तत्तु अनुकार्यम्। अनुकार्यं देवदत्तेन उक्तं गावी इति पदम्, अनुकरणं रमेशोक्तं गावी इति पदम्। यत्र यत्र अनुकरणं भवति तत्र तत्र सर्वत्र अनुकार्यम् अर्थो भवति तस्य अनुकरणस्य। अवगतं वा? यत्र यत्र अनुकरणं भवति तत्र सर्वत्र किं भवति? अनुकार्यम् एव अनुकरणस्य अर्थो भवति। परन्तु यदा अनयोर्मध्ये अनुकरणं भिन्नम् अनुकार्यं भिन्नम्, एवं वा? अनुकरणं यदस्ति तत्तु अर्थवत् भवति, अनुकार्यं यदस्ति तत्तु निरर्थकं भवति, एवं वा? अनुकरणं यदस्ति तत्तु अर्थवत् भवति, यतः तस्य अनुकार्यमेव अर्थः, अतः अनुकरणं सार्थकं भवति। अनुकार्यं यदस्ति तत्तु निरर्थकं भवति। सर्वत्र एवं नास्ति, परन्तु मुख्यतः एवं भवति। तस्य अन्य एव अर्थं भवति अथवा अन्य एव अर्थो भवति अथवा निरर्थकं वा भवति। अनुकरणस्य तावत् सर्वदा अनुकार्यम् एव अर्थो भवति। इदानीम् अनुकरणस्य अनुकार्यस्य च मध्ये भेदः व्याख्यायते। भेदः मया इदानीं व्याख्यातम्। अयं भेदः वर्तते इति। अनुकरणस्य सदा अनुकार्यमेव अर्थः भवति, अनुकार्यस्य क्वचित् निरर्थकत्वमपि भवति, क्वचित् अन्योपि अर्थः भवेत् सम्भवति। यदि सार्थकमेव प्रयुङ्क्ते, सार्थकं शब्दं प्रयुङ्क्ते, तं यदि अनुकरोति तदा तस्य पूर्वोक्तस्य पदस्य तावत् यः अर्थः अभिप्रेतो वर्तते स एव अर्थः भवति। एवं च अनुकरण अनुकार्ययोर्मध्ये भेदः विद्यते। अस्ति वा एवं? यदि योऽयं भेदः विद्यते तस्य अभेदविवक्षा यदि क्रियते, इत्युक्ते
अनुकरण अनुकार्ययोर्मध्ये यदि भेदः नास्ति इतिवत् अथवा भेदः न विद्यते इतीव यदि प्रयोगः क्रियते इत्युक्ते अनुकरणं यदस्ति तद् अनुकार्यं यदस्ति तद्वदेव अनुकरोति यः निरर्थकमेव अनुकरोति देवदत्तेन गावी इत्युक्तं रमेशोऽपि गावी इत्येव वदति तस्मिन्नेव अर्थे वदति नाम निरर्थे अथवा गो इत्यस्मिन्नेव अर्थे गावी इति पदम् अनुकरोति यज्ञदत्तं अथवा देवदत्तं रमेशः तथैव अनुकरोति तथैव कथम् अनुकरोति इति चेत् तस्मिन्नेव अर्थे अयमपि प्रयुङ्क्ते तस्मिन्नेव अर्थे अयमपि तदेव शब्दं प्रयुङ्क्ते तमेव शब्दं प्रयुङ्क्ते तदा अनुकरण अनुकार्ययोर्मध्ये भेदः न भवति भेदाभावे किं भवति सुबुत्पत्तिर्न भवति इत्यर्थः ओके अवगतं वा यदि भेदः नास्ति चेत् तर्हि अनुकरणम् अनुकार्यम् इति अयं व्यवहारः भवति वा इति चेत् तदपि न भवति इति अर्थात् देवदत्तः गौः इति शब्दस्य प्रयोगे कर्तव्ये गावै इति शब्दं निरर्थकं प्रयुङ्क्ते अथवा शास्त्रसम्मतम् अर्थहीनं शास्त्रसम्मतं यो अर्थः तद्हीनम् अर्थं तदीयं शब्दं प्रयुङ्क्ते गावी इति तथं रमेशः तं शब्दं तथैव अनुकुर्वन् तस्मिन्नेव अर्थे प्रयुङ्क्ते एषोऽपि गावी इति रमेशः गो इत्यस्मिन्नेव अर्थे निरर्थकं गावी इति पदमेव अनुकरोति देवदत्तेन उच्चारितं पदं तथैव अनुकरोति कस्मिन् अर्थे इति चेत् गौः इत्यस्मिन्नेव अर्थे इत्युक्ते देवदत्तोक्तस्य गाविशब्दस्य रमेशोक्तस्य च गाविशब्दस्य अनयोर्मध्ये भेदः नास्ति अभेदः वर्तते अनुकरणं तु अस्ति अनुकरणं तु अस्ति यथा एग्जाम् मध्ये यदि कश्चित् अनुकरोति पूर्वत्र उपविष्टस्य छात्रस्य पत्रं दृष्ट्वा यदि एषः अनुकरोति चेत् तर्हि सः सार्थको भवति वा निरर्थको भवति वा Nirarthak means what mistake Devdatta has done, same mistake Ramesh will do. Yes. परन्तु यदि सः सम्यक् करोति चेत् ईशोऽपि तथैव लाभं लभते वा No. लभेत् खलु यदि लभते नाम यदि पूर्वम् उपविष्टः यः बालकः सम्यक् लिखति प्रश्नपत्रिकायां तावत् सम्यक् लिखति तर्हि तम् अनुकरोति अन्यः कश्चित् कापि करोति सः सोऽपि तस्मिन्नेव अर्थे करोति खलु अस्य कृते तावत् अनुकरणं परन्तु अयं सार्थकस्य अनुकरणं तथैव अनुकरणं करोति भेदः नास्ति इत्येव अनुकरण अनुकार्ययोर्मध्ये भेदः नास्ति अस्ति वा भेदः यद्यपि एतद् अनुकरणं परन्तु अनुकरणम् अनुकार्यम् तनयोर्मध्ये भेदः नास्ति अतः समानाङ्कप्राप्तिः उभयोर्भवति खलु नाम अत्र सार्थको भवतु वा निरर्थको भवतु अनुकार्य अनुकरण द्वयोः मध्ये भेदः नास्ति इति भेदः नास्ति इति यदा विवक्षा भवति यदा विवक्षा अनुकरण अनुकार्ययोर्मध्ये भेदः न भवति इति विवक्षा भेदः तु वस्तुतः भवति परन्तु यदि अविवक्षा तस्य भवति भेदस्य अविवक्षा यदा भवति तदा अनुकार्यम् अनुकरणम् इति उभयं समानं भवति तदा निरर्थकस्य अनुकरणे सति अनुकरणमपि निरर्थकमेव भवति अनुकरणं निरर्थकम् अस्ति इति कारणेन सुबुत्पत्तिर्न भवति
नाम सु आदिप्रत्ययः तत्र न विधीयते न इति एव वा? भवन्ति इति। आ, सत्यं एवं। सत्यं सत्यं। हम्म। गवित्ययमाः इत्यत्र गवित्ययमाः इति प्रश्नस्य पृच्छकः किम् अभिप्रेतवान् इति चेत् अत्र गो इति शब्दस्य अनुकरणं करोति भवान्। तत्र अनुकरणस्य अनुकार्यम् अर्थः एवं च अयं गो इति पदं तावत् अथवा इदं गो इति पदं सार्थकं पदं। सार्थकस्य गोशब्दस्य प्रयोगे सुबादि उत्पत्तिः भवति, सुबादिप्रत्ययानाम् उत्पत्तिर्भवति। तत् किमर्थं न निर्दिश्यते अत्र? गौरित्ययमाः इति खलु भवेत्, गो इत्ययमाः इति कथम् इति। गौरित्ययमाः इति खलु भवेत् प्रयोगः, कथमत्र सुविभक्तिम् अकृत्वा गो इत्ययमाः गवित्ययमाः इति उच्यते? नाम अस्य पूर्वतनं वाक्यं किं स्यात्? इदं तु अनुकरणं वाक्यम्। अस्य पूर्वतनम् अनुकार्यं वाक्यं कथं भवति? देवदत्तः गौः इति प्रयोक्तव्ये सः किं कृतवान्? विभक्तिम् अकृत्वा प्रयुक्तवान्। कथं? गो इति। अयं गो इति वदति सः। अयं गो इति कथं वदेत्? अयं गौः इति वदेत्। परन्तु देवदत्तः विभक्तिम् अकृत्वा गोपदार्थं दृष्ट्वा विभक्तिम् अकृत्वा अयं गो इति वदति। अयं गो इति दृष्ट्वा तस्य प्रयोगमेवं दृष्ट्वा यज्ञदत्तः किं करोति? अररे भवता गो इति अयमाः, अयं तु गो इत्ययमाः, अयं तु गो इत्याह, वस्तुतः गौः इति वक्तव्यम् इति मनसि निधाय कः अनुकरणं कुर्वन् यज्ञदत्तः किं करोति? अयं गो इति आह। अयं देवदत्तः गौः इति प्रयोक्तव्ये गो इति आह इति वदति। इदानीम् अनुकरणस्य अनुकार्यम् अर्थः इति कृत्वा गो इति पदस्य यद्यपि गोपदार्थः नास्ति, परन्तु पूर्वोक्तस्य देवदत्तोक्तस्य गोशब्द एव अर्थः। अनुकरणस्य सदा अर्थवत्वं भवति। अर्थवत्वम् अस्ति इति कारणेन किमर्थमत्र सुबुत्पत्तिः नास्ति इति चेत् अभेदविवक्षायां सुबुत्पत्तिर्न भवति। अनुकरणस्य अनुकार्ययोर्मध्ये अभेदविवक्षा यदा भवति तदा निरर्थकमेव भवति, तदपि सार्थकं न भवति, सुबुत्पत्तिर्नैव भवति। अवगतं वा? असति अर्थवत्वे विभक्त्युत्पत्तिर्न भवति। अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् इति सूत्रम्। अर्थवत्वे सति प्रातिपदिकत्वं, प्रातिपदिकत्वे सति सुबुत्पत्तिः। अर्थवत्वाभावे प्रातिपदिकत्वं नास्ति, प्रातिपदिकत्वाभावे सुबुत्पत्तिरपि नास्ति। अतः गवित्ययमाः ओकारान्तं पदम् इतौ परतः सम्भवति इति। ओकारान्तं पदम् इतौ परतः सम्भवति। अतः एतत् प्रत्युदाहरणाय तिष्ठति। पृच्छकः इदं साधु प्रत्युदाहरणं नास्ति इति मनसि निधाय एतत् सर्वम् उक्तवान्। अतः तं समाधत्ते। अत्र अनुकरण अनुकार्ययोर्मध्ये भेदस्य अविवक्षितत्वात् अर्थवत्वाभावात् तस्मिन् अभावे तस्य अर्थवत्वाभावे विभक्तिरपि न भवति। अवगतं वा? इदानीं शाकल्यग्रहणं किमर्थम् इति चेत् शाकल्यग्रहणं विभाषार्थं विकल्पेन प्रगृह्यसंज्ञा यथा स्यात् इत्येवमर्थम् अत्र शाकल्यग्रहणं कृतम्। शाकल्यग्रहणं विभाषार्थम्। इतौ इति किमर्थम् इति चेत् वायो अत्र यदि पदकाराः अकारादिपदं यदा उपयुङ्क्ते तत्र अनार्षस्य अत्र पदस्य परे, अत्र शब्दे परे किं भवति? वायो इति ओकारान्तः योऽयम् ओकारः सः सम्बुद्धिनिमित्तकः एव, परन्तु अत्र शब्दः परे वर्तते, न तु इति शब्दः। इति शब्दाभावे तत्र सम्बुद्धिनिमित्तकस्य ओकारस्य प्रगृह्यसंज्ञा न भवति, वायोऽत्र इत्येव भवति। अनार्ष इति किमर्थम्? सम्बुद्धौ शाकल्यस्य इतौ इति एतावदेव किमर्थं सूत्रं न रचितं सूत्रकारेण इति चेत्
अनार्षशब्दस्य अभावे अत्रापि स्यात्। कुत्र? काठकसंहितायाम् एवं वर्तते, एतागा ब्रह्मबन्ध इत्यब्रवीत् इति। एताः काः ब्रह्मबन्धो इति अब्रवीत्, हे ब्रह्मबन्धो इति अब्रवीत्। ब्रह्मबन्धो इत्यब्रवीत् इति वस्तुतः, परन्तु अयम् इति पदं यदस्ति तत् आर्षम् इति पदं वेदे एव तथा निर्दिष्टम्। वेदे एव इति पदं वर्तते, एतागा ब्रह्मबन्ध इत्यब्रवीत् इति। तत्र इति पदं तावत् आर्षमेव अस्ति, अतः अनार्षं नास्ति। आर्ष इति पदं वर्तते, अस्मिन् पदे परतः सम्बुद्धिनिमित्तकस्य ओकारस्य किं न भवति? प्रगृह्यसंज्ञा न भवति। अनार्षे इतौ प्रगृह्यसंज्ञा भवति, आर्षे इतौ किं न भवति? प्रगृह्यसंज्ञा न भवति। प्रगृह्यसंज्ञा भावे किं भवति? ओकारस्य अवादेशः, मकारस्य च लोपः। एतागा ब्रह्मबन्धो, ओकारस्य इतौ परतः अवादेशः, ब्रह्मबन्धव इति मकारस्य लोपः। एतागा ब्रह्मबन्ध इत्यब्रवीत्। अवगतं वा? अस्तु। This last part, ब्रह्मबन्ध न अवगतम्। हाँ, ब्रह्मबन्धो इति एकं पदं, ब्रह्मबन्धु इति उकारान्तस्य वर्णान्तस्य पदस्य सम्बोधनं ब्रह्मबन्धो इति। हे ब्रह्मबन्धो इति। इदानीं सम्बुद्धिनिमित्तकः ओकारः इति परतः वर्तते, परन्तु अयम् इति शब्दः आर्षः वर्तते, वेदे एवमेव उक्तं वर्तते, ब्रह्मबन्ध इत्यब्रवीत् इति। अयम् इति पदम् अथवा इदम् इति पदम् आर्षं वर्तते, अनार्षं नास्ति। वेदे एवमेव उक्तं वर्तते, इदमेव वाक्यं, वेदवाक्यं। एतागा ब्रह्मबन्ध इत्यब्रवीत् इति एतत् सम्पूर्णं वेदस्य वाक्यं, काठकसंहितायाम् एवं वर्तते। अत्र इति पदं वर्तते, ब्रह्मबन्धो इति सम्बुद्धिनिमित्तकः ओकारोऽपि वर्तते। अत्र किमर्थं प्रगृह्यसंज्ञा नास्ति इति चेत् अयम् अथवा इदम् इति पदं यदस्ति तत् आर्षम् इति पदम्, अनार्षं नास्ति। अनार्ष इति अस्मिन् सूत्रे न स्यात्, तर्हि अत्रापि प्रगृह्यसंज्ञा प्रवर्तेत, ब्रह्मबन्धो इत्यब्रवीत् इति स्यात्। ब्रह्मबन्ध इत्यब्रवीत् इति न भवति। अवगतं वा? आम् आं महोदय। अस्तु, प्रष्टव्यं किमपि अस्ति वा? अस्तु, तर्हि अत्र समापयामः। धन्यवादः महोदय। धन्यवादः। सर्वेभ्यः राम राम। राम राम, धन्यवादः। धन्यवादः।